श्रीमद्भगवद्गीता अथ द्वादशोऽध्याय भक्तियोगो अर्जुनोवाच एवं सततयुक्ता ये भक्तस्तं पर्युपासते ये चापस्कर्मव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मयावेशो मनो एवं नित्ययुक्ता उपासते श्रद्धया परयोपेतस्ते मे युक्तो तममतः। एतक्षरमुनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्तं च कूटस्थमचलं ध्रुवम्। संयमेन्द्रियग्रामं सर्वत्र समबुद्धय ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तशक्तचेतसाम् अव्यक्ता हि गति दुःखं देहबुद्धिरवाप्यते। एतु सर्वाणि कर्माणि मयि संन्यासमत्पराः अनन्येनैव योगेन मां ध्यायन्तो उपासते तेषामहं समुद्धृता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मया वेशितचेतसां। मय्येव मनयाध्वस्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अथ ऊर्ध्वं न संशयः। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय। अभ्यासयोऽपि असमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अथैदाप्तशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानाभ्यासं ज्ञानं ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागाच्छन्ति अनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समो दुःखसुखक्षमिः सन्तुष्टः सततं योगी यतात्मोदीरनिश्चयः मर्यापितो मनोबुद्धि मद्भक्तो समे प्रियः। यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगै उन्मुक्तो यः च मे प्रियः। अनपेक्षो शुचिदाक्ष्यो उदासीनो गतो व्यतः सर्वारम्भो परित्यागी यो मद्भक्तो समे प्रियः। यो न हि श्रुति न दृष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी बुद्धिमान् यः समे प्रियः। समः शत्रुौ च मित्रे च तथा मानापमानयोः शीतोष्णो सुखदुःखेषु समो सङ्गो विवर्जितः। तुल्यो निन्दास्तुतिमौनि सन्तुष्ट येन केनचित् अनिकेतः स्थिरमति बुद्धिमान् मे प्रियो नरः। एतु धर्ममिदम् इदं यथाक्तं पर्युपासते श्रद्धुतानमत्परमा भक्तास्ते अतीव मे प्रियः। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे भक्तियोगो नाम द्वादशोऽध्यायः समाप्तः।